कोरोना प्रकरणेषु नैयून्यम् अभिलक्ष्य उत्तरप्रदेश, मध्यप्रदेश, महाराष्ट्र सदृशेषु विभिन्न राज्येषु पूर्णागमन निर्गमरोधे आंशिकं शैथिल्यम्। उत्तरप्रदेशे 61 जनपदेषु कोरोनागमन निर्गमरोधे नियमानां काठोर्येण अनुपालने अपि कथञ्चित् शैथिल्यं भविष्यति। देशे विगत 50 दिवसेषु सर्वाल्प कोरोना प्रकरणानि। केन्द्र प्रशासनेन राज्येषु केन्द्रशासित प्रदेशेषु च प्रवर्तमानस्य सूच्यौषधप्रयोगाभियानस्य समीक्षा कृता। सूच्यौषधानां प्रयोगे गतिम् आनेतुं सूच्यौषधानाम् उपलब्धतायां वर्धने अपि विमर्शः जातः। 18 वर्षात् 44 वयोवर्षीयेभ्यः 2 कोटि संख्याकेभ्यः जनेभ्यः सूच्यौषधं प्रदत्तम्। आर्थिक मंचे केन्द्र प्रशासनाय अल्पविश्रान्तिः। चतुर्थ त्रैमासिके सकलगृहोत्पादस्य वृद्धिः 1.6% वर्तते। 2020-21 वित्तीयाब्दे वृद्धिप्रातिशत्यं ऋणात्मकं 7.3% वर्तते। मुख्यार्थिक परामर्शकेन कथितं यत् इयम् अपचितिः अनुमानपेक्षया न्यूनम् अस्ति। उत्तर भारतस्य विभिन्न क्षेत्रेषु यः रात्रौ झञ्झावात तडित तीव्रवातादिभिः सह वृष्टिः अभवत्। अनेन बहुत्र विद्युत्स्तम्भः, वृक्षाश्च पतिताः। समग्रतः वृष्ट्याः जनाः आतपातः शान्तिं प्राप्नुवन्ति। एशिया महाद्वीपीय मुष्टि प्रतियोगितायां भारतस्य प्रदर्शनं भद्रतरम्। आहत्य 19 सदस्यात्मकदलेन 2 स्वर्णपदके, 5 रजतपदकानि, 8 कांस्यपदकानि विजितानि। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ताप्रसारणे अस्मिन्। अथ वार्ताः विस्तरेण। देशे कोरोना संक्रमणस्य द्वितीय लहरीक्रमे स्थितिः कथञ्चित् भद्रायते। देशे प्रतिदिनं कोरोना संक्रमण प्रकरणेषु नैयून्यं दृश्यते। विगत 18 दिवसेभ्यः स्वस्थीभूतानां संख्या नूतनप्रकरणानाम् अपेक्षया अधिका वर्तते। स्वास्थ्यमन्त्रालयानुसारेण देशे विगते अहोरात्रे साकल्येन 34,000-250,000 नूतनप्रकरणानि पञ्जीकृतानि। देशे सक्रियप्रकरणानां संख्या 92,20,000-20,00,000 वर्तते। सहैव विगत 24 होरासु 38,000-2,00,000 संख्याकाः जनाः स्वस्थीभूताः। साम्प्रतं देशे कोरोना प्रकरणानां सकारात्मकता प्रतिशतता 22.7 संजाता। देशस्य स्वस्थता प्रतिशतता 60.19 संजाता। केन्द्र प्रशासनेन राज्येषु केन्द्रशासितप्रदेशेषु च प्रवर्तमानस्य सूच्यौषधप्रयोगाभियानस्य समीक्षा कृता। सूच्यौषधानां प्रयोगे गतिम् आनेतुं सूच्यौषधानाम् उपलब्धतां वर्धने अपि विमर्शः जातः। 18 वर्षात् 44 वयोवर्षीयेभ्यः 2 कोटि संख्याकेभ्यः जनेभ्यः सूच्यौषधं प्रदत्तम् अस्ति। देशे कोरोना संक्रमणस्य द्वितीय लहरीक्रमे स्थितिः कथञ्चित् भद्रायते। देशे प्रतिदिनं कोरोना संक्रमण प्रकरणेषु नैयून्यं दरीदृश्यते। सर्वम् ईदृशं क्रमं वीक्ष्य नैकेषु राज्येषु एकैकशः आगमनिर्गमरोधप्ररोधादेशः अपि अचिरात् समुद्घोषितः भवेत् इति आकल्यते। यद्यपि नैकेषु राज्येषु आगमनिर्गमरोधप्ररोधस्य घोषणा स्यात्। राज्यानां स्थितिं समीक्षामहे यदि तर्हि दिल्ल्याम् अद्य आरभ्य आगमनिर्गमरोधादेशे शैथिल्यम् आनेष्यते इति संभावना। किन्तु अत्रापि कोरोनारोधि नियमानां पालनम् आवश्यकं भविष्यति। उत्तरप्रदेशे प्रवर्तित रोधादेशे शैथिल्यं भविष्यति। इदं शैथिल्यम् अद्यारभ्य प्रवर्तयिष्यति। एतत् अन्तर्गतं प्रदेशे शनिवासरं रविवासरं च अतिरिच्य सप्ताहे 5 दिवसेषु आपणानि समुद्घाट्यन्ति। मध्यप्रदेशे कोरोना मितिः प्रतिशतं 8.1 संजाता। नैकेषु जनपदेषु शिथिलता आपद्यते। कतिचित् स्थलेषु अद्यारभ्य शिथिलता भविष्यति। हिमाचलप्रदेशे कोविड महामार्याः द्वितीयचरणात्मकं प्रकोपं निध्याय प्रवर्तितकाठोर्यम् अधुना शैथिल्यं याति। अधुना राज्ये सोमवासरात् आरभ्य शुक्रवासरं यावत् प्रातः 9 वादनतः 2 वादनं यावत् आपणानि समुद्घाट्यन्ते।
महाराष्ट्रे कोविड-19 कारणेन प्रवर्धितरोधादेशः आगामि 15 दिवसेभ्यः अग्रे सारितः। अधुना अयं रोधादेशः जून मासस्य 15 दिनं यावत् भविष्यति। जनपदेषु स्थितिम् आलक्ष्य किञ्चित् शैथिल्यम् अपि आपादयिष्यति। सेंट्रल विस्टा इत्येतं प्रकल्पं स्थगितीकर्तुं या याचिका दिल्लीस्थ उच्च न्यायालये प्रस्तुता तस्याः विषये न्यायालयेन यः स्वनिर्णयः प्रदत्तः। उच्च न्यायालयेन केन्द्रप्रशासनं प्रति कथितं यत् सेंट्रल विस्टा इत्येतस्मिन् प्रकल्पे कार्यं निर्बाधरूपेण प्रचलिष्यति। न्यायालयेन एतद्विषयिकी याचिका निरस्तीकृता। उच्च न्यायालयेन उदमपि कथितं यत् एषः राष्ट्रस्य गौरवसम्बद्धः प्रकल्पः अस्ति। अस्मिन् प्रकल्पे व्यवधानं न स्यात्। न्यायालयेन याचिकाकर्तुः कृते 1 लक्षरूप्यकाणां दण्डस्य घोषणा अपि विहिता। अस्मिन्नेव प्रसंगे सत्तापक्षेन विपक्षः निन्दितः। केन्द्रीयनगरीयावासमन्त्री हरदीप सिंह पुरी वर्येण उक्तं यत् सेंट्रल विस्टा इत्यस्य प्रकल्पस्य विषये विगतकतिपयकालात् विपक्षिदलानि मिथ्याप्रचारं कुर्वन्ति। कॉस्ट पे मैं आपको बताना चाहता हूं, इसमें इन्होंने बोला कि पता नहीं कितने हजार करोड़ एक किसी का आवास बनाने में लग रहे हैं, किसी ने कुछ बोला। इस समय 2 प्रोजेक्ट्स आर अंडर इंप्लीमेंटेशन एंड दोज आर द न्यू पार्लियामेंट बिल्डिंग और सेंट्रल विस्टा एवेन्यू। सेंट्रल विस्टा एवेन्यू राजपथ, उसकी ब्रॉडनिंग। ये क्यों प्रायोरिटी बेसिस पे ये 2 सेगमेंट्स पे हम काम कर रहे हैं? क्योंकि 2022 में 75th anniversary celebrations, we had always planned कि these will be held in the new parliament building. केन्द्रीय मंत्रिणा महामारी काले अस्मिन् प्रकल्पे विभिन्नासु परियोजनासु धनराशेः व्ययसम्बद्ध प्रश्नानाम् अपि उत्तरं प्रदत्तम्। तेन कथितं यत् केन्द्रप्रशासनेन सूच्यौषधप्रयोगाभियानाय 35 कोटिसहस्ररूप्यकात्मकं धनराशिः प्रदत्तः। भाजपा दलाध्यक्षेण जेपी नड्डा वर्येण दृश्यश्रव्यपरान्तर्जालीय माध्यमेन हिमाचल प्रदेशस्य बिलासपुर हमीरपुर जनपदयोः प्राणवायु उत्पादन संयंत्रस्य शिलान्यासः कृतः। सममेव हिमाचल राज्याय चिकित्सकीय उपकरणानि साहाय्यसामग्र्यः च प्रेषिताः। केन्द्रीय वित्त राज्यमंत्री अनुराग सिंह ठाकुरः साहाय्यसामग्र्याः व्यवस्थां कृतवान्। अवसरे अस्मिन् जेपी नड्डा वर्येण उक्तं यत् अस्मिन् कोरोना महामारी काले भाजपादलस्य कार्यकर्तारः सेवाभावेन कार्यं कुर्वन्तः सन्ति। अपरतः अन्यदलानि स्वजीवनरक्षणम् एव चिन्तयन्ति। अपि च अस्मिन् कोरोना काले विपक्षिदलानि राजनीतिम् अपि कुर्वन्ति। सूचना प्रसारण मंत्रालये तत्सम्बद्ध प्रसारण समूहेषु च कर्मिकानां तेषां परिवारस्य सदस्यानां च कृते सूच्यौषध प्रयोगाभियानं जवीयस्य गत्या प्रवर्तते। अवसरेऽस्मिन् सूचना प्रसारण मंत्रिणा प्रकाश जावडेकरेण सर्वे वार्ताहराः प्रार्थिताः यत् ते हस्तप्रक्षालनं सामाजिक दौर्यानुपालनं च कुर्युः। मैं सभी मीडिया जो टेलीविज़न चैनल्स और समाचार पत्र है या डिजिटल पोर्टल्स है, सबको आग्रह करता हूं कि वो कोविड के संबंध में ये जो सावधानियां बरतनी है उसको बार बार लोगों के सामने लाए और समाज में ऐसा माहौल बनाए ताकि 18 उम्र से ऊपर जिनकी आयु है वो सब लोगों का टीकाकरण दिसंबर तक पूरा हो जाएगा। सर्वोच्च न्यायालयेन कथितं यत् असौ दिनद्वयान्तरे केन्द्रीय माध्यमिक शिक्षा मंडलस्य अपि च ICSE अर्थात भारतीय माध्यमिक शिक्षा प्रमाणपत्र मंडलस्य च 12 कक्षायाः वार्षिक परीक्षायाः आयोजनं निरस्तीकरणं वा इत्यस्मिन् विषये निर्णयं करिष्यति। केन्द्र प्रशासनेन विषयेऽस्मिन् स्वीय पक्षम् उपस्थातुं गुरुवासरं यावत् समयः अभियाचितः। महान्यायवादिना सर्वोच्च न्यायालयः संसूचितः यत् एतत् विषये निर्णयं कर्तुम् एकम् उपवेशनं समाकारितम् अस्ति। अवधेयमस्ति यत् सर्वोच्च न्यायालये कोविड-19 महामारीं निध्याय एतत् परीक्षाः निरस्तीकर्तुं याचिका पञ्जीकृता अस्ति। सेवानिवृत्तिकोषस्य प्रबन्धननिकायेन कार्मिक भविष्यनिधि संघटनेन अशेषे हि देशे कोरोना संक्रमणस्य द्वितीयलहरीम् आलक्ष्य स्वीय 5 कोट्यधिक अंशधारकेभ्यः साहाय्यदृशा भविष्यनिधिकोषात् द्वितीयवारं धनं निष्कासयितुम् अनुमतिः प्रदत्तः।
ध्येयमस्ति यत् कार्मिकभविष्यनिधिसङ्घटनेन गतवर्षस्य प्रारम्भे चरणे स्वीयसदस्येभ्यः कोरोनामहामारीं कारणात् आकस्मिक आवश्यकताः सम्पूरयितुं धननिष्कासनस्य अनुमतिः प्रदत्तः। एतत् अन्तर्गतं मासत्रयस्य मूलवेतनं, महार्घदेयम् अथवा निधेः 75% धनं यत्किमपि न्यूनं स्यात् तस्य निष्कासनस्य अनुमतिः कार्मिकभविष्यनिधिसङ्घटनेन प्रदत्तः। श्रममन्त्रालयस्य वक्तव्यानुसारेण कोविड-19 अग्रिमसौविध्य स्वीकृतवद्भ्यः अयं राशिः नैव प्रत्यार्पणीया भविष्यति। आर्थिकमञ्चे केन्द्रप्रशासनाय अल्पविश्रान्तिः। चतुर्थत्रैमासिके सकलगृहोत्पादस्य वृद्धिः 1.6% वर्तते। 2020-2021 वित्तीयाब्दे वृद्धिप्रातिशत्यं ऋणात्मकं 7.3% वर्तते। मुख्यार्थिकपरामर्शकेण कथितं यत् इयम् अपचितिः अनुमानापेक्षया न्यूनम् अस्ति। सममेव विक्रयण आध्मानप्रातिशत्यं 6% अस्ति। उत्पादने च विवृद्धिः वर्तते इति संकेतः दृश्यते। देशे खाद्यान्नोत्पादनस्य स्थितिः भद्रतरा इत्याशङ्क्यते। मुख्यार्थिकपरामर्शकेण प्रोक्तं यत् कोरोनासङ्क्रमणस्य द्वितीयप्रवाहे अर्थव्यवस्थायां विशेषप्रभावः न भविष्यति, अथ च जून मासानन्तरं कोरोनासङ्क्रमणस्य प्रभावः अल्पायते। ऋतौ परिवर्तनं पुनरपि दृष्टिपथम् आयातं। यः निशीथे राष्ट्रीय राजधानी क्षेत्रे तीव्रवातेन सह वृष्टिः जाता। उत्तरप्रदेश, पञ्जाब, हरियाणा, चण्डीगढ़, दिल्ली इत्येतेषां नैकस्थानेषु झञ्झावाततडिततीव्रवातादिभिः सह वृष्टिः अभवत्। ऋतुविज्ञानविभागानुसारेण अग्रे अपि वातप्रचलनेन सह वृष्टिः अनुमीयते। समग्रः एतेन आतपात् कथञ्चित् मुक्तिम् अनुभवन्तः सन्ति जनाः। भारतीयेन ऋतुविज्ञानविभागेन तावत् इदम् अस्ति अनुमितं यत् श्वः परश्वः च अल्पा वृष्टिः भवितुं शक्नोति। ततः पूर्वम् एव एतेन विभागेन अनुमितम् एव आसीत् यत् जून मासस्य 3 दिनाङ्के देशे प्रावृषः सत्रम् आरब्धुं शक्यते इति। दुबय्यां क्रीड्यमानायाम् एशिया महाद्वीपीय मुष्टिमुष्टि प्रतिस्पर्धायां 91 भारमिते वर्गे भारतेन स्वर्णपदकं विजितं। प्रतिस्पर्धायाम् अस्यां भारतीयमल्लेन त्रिवारं विश्वविजेता अपि च रियो ओलम्पिक् स्पर्धायां रजतपदकविजेतारं कजाकिस्तानस्य मल्लं वासिली लेविट् इत्येनं पराजितवत्। अपरतः शिव थापा, अमित पंघालः च पराजयं प्राप्तवन्तौ। वार्तासंस्करणम् एतत् सम्पद्यते। अधुना अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।